हिरण्यगर्भाभ्यां नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः श्री सची पुरंदराभ्यां नमः मातृ पितृ चरणकमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः लंबोदरस्य विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशेतानि नामानि यमटेत् शृणुयादपि नित्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटस्यैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नावदनं ध्यायेत् सर्वविघ्नोपशान्तये सिद्धार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके त्र्यम्बके गौरी नारायणी नमोस्तुते सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् सिद्धिं ब्रह्मेशानजनार्दन येषां हृदयस्थो भगवान् मङ्गलायं तनो हरि तदेव लग्नां सुदिनां तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपतितेन्द्रियः स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरक्ष्यामो हृदयस्थो जनार्दन यत्र योगेश्वरः कृष्णो यत्र पार्थौ धनुर्धरः श्री विजयो भूतिर्वाणी तिरुमतिर्मम सर्वे स्वार्थकार्येषु प्रभु विद्यार्थे लभते विद्यां धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिं जावेद्गणापतिं पुत्रं शाभिर्वादं फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्रो कया अष्टेभ्यो ब्राह्मणे चत्वारि कृत्वाय समर्पयेत् तस्या विद्या भवेत् सर्वागणे ओम अग्नये प्राणाय स्वाहा ओम अग्नये अपानाय स्वाहा ओम अग्नये व्यानाय स्वाहा ओम अग्नये उदानाय स्वाहा मध्ये पानीयजलं समर्पयामि पुनः पूजयेत् ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा હવે આને પેલા ધોઈ દેનો એટલે પણ એમ બેહું છે ને માર જોડે આઈ આવતી રે જા તું देवर्षुवाच सप्रादय सुरगणादिहते तस्मेन्दोरात्मनि दुरारि बले च वीर्या आन्द्रोष्टो प्राणदीनां रजिनो नरां च वाक्पीप्राज्ञपुरकोत्कवचारुरेया देव्याय या ददमिदं जगदा
भाग्यादास्मभिदधातु शुभानिशाना यस्य प्रभावमतुलं भगवानन्तो ब्रह्महरस्य न वक्तुमलं पदं च साचण्डिका किल जगत्परिपालनाय नाशाय च शुभमयस्य मतिं करोतु या श्री स्वयं सुकृतियां भवनेश्वरलक्ष्मी पापात्मनां हृदयां हृदयेषु बुद्धि दादलाङ्कुलजनां प्रबोधास्य राज्य स्वाङ्गान्नदास्म परिपालय देवी विश्वाम् वेषु चरितानि दवात्यानि सर्वेषु देव्यसुरदेवगणादिकेषु समस्त जगदां त्रिगुणाभिदोषे न ज्ञायसे हरिहर देवीरप्यभारा सर्वत्रया किलमिदं जगदां शभूतम् भव्याकृताय परमा प्रकृते त्वमाद्य दिव्ये कुसुर्वे नन्दनोद्भवे सच्चिदां जगदां धात्रीधावन्धामुले बले भक्त्या समस्तै त्रिदशै दिव्यै धूपै सुधूपिता प्रसादसुमुखे समस्तां प्रदासुरा देव्युवाच श्रीयदादृशं सर्वे अस्मत्तो विभाजिता देवा ऊचुः भगवत्यकृतं सर्वं न किञ्चित् तव शिष्यते यदयं यतः शत्रुरस्माकं महिषासुरः त्वयस्माकं महेश्वरी संस्मृता तन्नो हिंसेदा परमापद यश्च मर्त्यस्तवेरस्मिस्पस्तोत्यस्य मयानने तच्च वित्तरविभवैर्गणदारादिसम्पदा प्रसन्न त्वं भवेता सर्वदाम्बिके इति ऋषिरुवाच सरिता देवे जगतोर्थे तदात्मनः तदेत्युक्त्वा भद्रकाले बभूवन्तरहिता नृपा ये दत्कलिदम्बोगा सम्भूता सायना पुरा देवी देवा शरीरेभ्यो जगत्त्रयिते शनि पुनश्च गौरीदेहात्सा सौलबोधाय नामः वदाय दुष्टदैत्यानां तदा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानामुपकारिणे तच्छ्रुष्वं मया ख्यातां यथा वक्तधियामि ते ॐ बोधस्वादित्या रुद्रा वसवसमिन्धनं बोधब्रह्माण्डो वसुनेथ जगने गजेन त्वन्तं वं वरुणाय समासत्या सन्तु जनमानस्य कामाः બેગને જમો પકાડો લાવો અને હળવે લઈને વચ્ચે મૂકવાનો પ્રયત્ન કરો બોલો ત્રિજા મુંડા जगमग जगमग
આય ભૂલ ચૂક કરજો મારે માપ ભૂલ ચૂક કરજો માપ જીવડા જગમગ જગમગ થાય આય જીવડા જગમગ જગમગ થાય આય આય તે નામોદ મગને આય જીવડા જગમગ જગમગ થાય આય કરબોર કૌરા કરુણાવતારમ મંદારકારમ ગુણવેન્દ્રારમ સદાવતારમ લવ્યારમ ભવન ભવાની સદમ નમામિ પરમંગલમ શિવે સર્વદાદિતે શરણ્ય બ્રહ્મકે ગૌરે નારાયણી નમોસ્તુતે નારાયણી નમોસ્તુતે ભૂખ ચડી ત્યાંથી લાપસી દેવાની છે લાવ દે ઘડીક નાન ને ઉભા રહેજો તમે આવા બધાને દેવાની છે લાગત તારા ઉભા જ રહેજો ઘડીક હા બધાની જ હા ભાઈ કે જો બિયારણ આલો પાછળ ભીતર હ ગાડી કેટલી આપણને ખબર નહીં એક જ આપણને ચમચી વાડકી એક બધી આપી ખીર બી છે દાળ બી છે ખીર ક્યાં શું છે શું હશે ખીર છે એક બાર અહીંયા ખાવા તો तो जैसे आप देख पा रहे हैं हम यहाँ पर भौतिक के नए घर में है क्या जगह का आप घर दिखा घर दीजिए देखिए सबको। घर हाँ, देखिए आप लोग आप पूरा ले लीजिए फिर मिलते हैं बाद में।
What is the function all about? वास्तु, हवन, पूजा एंड सत्यनारायण भगवान जी की कथा और भोजन समारोह। तो ये सारे फंक्शन आज के दिन पे हो रहे थे और अभी चल रहा है भोजन समारोह का फंक्शन। और अंदर सारी पूजा हवन वो सब हो गया, फिर उसके बाद सत्यनारायण भगवान जी की कथा होगी। Yeah.